कुबेराय वैश्रवणाय महाराजाय नमः। स्वस्ति साम्राज्यं भोजं स्वराज्यं वैराज्यं पारमेशं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै सार्वभौमः सार्वायुगयादात्परादात् पृथिव्यै समुद्रपर्यन्ताया एकराडति तदपि श्लोको अभिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्गृहे आविक्षितस्य कामप्रेम विश्वे देवा सभाषद विश्वतक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाह्व्याम् भवति सम्पदत्रयीर्द्यावा भूमिं जनयन् देवैकः शिवन्ति कावकुलजम् भगपाटलाब्जे पुण्णाङ्गजाद्यकरवी ललसार पुष्पे बिलव प्रवाल तुलसी दलमञ्जरी त्वां पूजयामि जगदीश्वर मे प्रसीद। नानासुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाणा परमेश्वर। हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात्। हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरिः ओम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ओम् आञ्जनेयाय विद्महे पवनपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरिः ओम् महासरस्वत्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो महासरस्वती प्रचोदयात्। हरिः ओम् हंसाय विद्महे परमहंसाय धीमहि तन्नो सूकः प्रचोदयात्। वंशे भूषितकरान् नवनीरराभान् पीताम्बरादरुणविम् बफलाधरुष्टाम् पुरणेन्दुसुन्दरमुखा दरविन्दनेत्रान् कृष्णात् परं किमपि त्वमहं न जाने। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। मुनेव माता च पिता त्वमेव बन्धु च सखा त्वमेव।